रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। सर्वेभ्यो महनीयेभ्यो नमः। संस्कृतभारत्याः जयपुर प्रांतीय अधिकारिभ्यः सर्वेभ्यः नमः। तेषां कृते विशेषतः कार्तज्ञं निवेदयामि यत्ते प्रतिवासरं भगवतः श्रीरामभद्रस्य गुणानुवादाय अवसरं कल्पयित्वा अस्मान् अनुगृह्णन्ति इति। अद्य श्रीरामगुणकथामन्दाकिन्याम् अनुभूयमानः गुणः कृतज्ञत्वरूपः। यतः प्रश्नक्रमः तथैव वर्तते, कोन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च इति। धर्मज्ञत्वप्रश्नानन्तरं कृतज्ञत्वप्रश्नः। अतः यथा भगवता वाल्मीकिना प्रश्नः कृतः तमेव क्रमम् अनुरुध्य वयमिदानीं भगवतः गुणान् अनुभवन्तः स्मः। तस्मिन् क्रमे कृतज्ञत्वरूपं गुणम् अद्य अनुभवामः। तत्र कृतज्ञत्वस्य गुणस्य अनुभवात् पूर्वम् अस्माभिर्ज्ञातव्यं कृतज्ञता केन कर्तुं शक्यते, कृतज्ञत्वरूपः गुणः कस्मिन् भवेदिति। यः उपकारं प्राप्नोति उपकर्तारं प्रति उपकृतेन कृतज्ञता धारणीया भवति। यः उपकर्तुं शक्नोति सः उपकरोति, यः उपकारं प्राप्तुम् अर्हति सः उपकृतो भवति। अतः उपकृतेन उपकारिणं प्रति अनेन मम उपकारः कृतः इति वारं वारं यत् अनुसन्धानं वर्तते, तादृश अनुसन्धानानुरूपः यः व्यवहारः वर्तते, तस्य अनुसन्धानस्य व्यवहारस्य च हेतुभूतो यो गुणः सः कृतज्ञताख्यः गुणः। अस्यैव गुणस्य प्रतिकोटिभूतः कश्चित् अवगुणः वर्तते, दोषः वर्तते, कृतघ्नत्वरूपः। अयं च कृतघ्नताख्यः दोषः शास्त्रेषु बहुधा निन्दितः। पंचभ्योऽपि महापातकेभ्यः निकृष्टः अयं दोषः कृतघ्नताख्यः दोषः। अतः पञ्चानामपि महापातकानां शास्त्रेषु परिहारः उपदिष्टः। परन्तु कृतघ्नस्य कृते उक्तं कृतघ्ने नास्ति निष्कृतिः इति। तस्य कृतघ्नतारूपस्य पापस्य परिहारः एव नास्ति इति। शास्त्रेषु एवमपि उच्यते, ये तावत् क्रूराः हिंस्रकाः मांसाशिनः पशवः सन्ति, वन्यपशवः, तेऽपि पशवः कृतघ्नस्य मांसं, कृतघ्नस्य मनुष्यस्य मांसं परिहरन्ति इति। अतः कृतघ्ने तावान् दोषः शास्त्रेषु प्रतिपादितः। अत्र प्रासङ्गिकं किञ्चित् स्मर्यते, तद्वदामि च। सङ्कल्पसूर्योदयनामकं किञ्चित् नाटकम् आचार्यैः वेदान्तदेशिकैः विरचितं। तस्मिन् नाटके कृतघ्नम् अधिकृत्य कश्चित् श्लोकः स्मृतः, अतः वदामि। प्रथितं पातकिवर्गं कृतघ्न एकः समस्तम् अतिशेते, तमिमं क्रियमाणघ्नः तमपि दुरात्मा करिष्यमाणघ्नः इति। अतिसुन्दरः श्लोकः। पातकीनां वर्गः वर्तते लोके, बहुविधानि पातकानि, तानि पातकानि कृत्वा पातकीनां यः समूहः सञ्जातः सः लोके वर्तते एव। प्रथितं पातकीनां वर्गं तम् एकः कृतघ्नः अतिशेते। समस्तमपि पातकीवर्गम् एकः कृतघ्नः अतिशेते। सर्वानपि पापिनः सर्वेषामपि पापिनाम् अपेक्षया अयं कृतघ्नः अतिशयितः वर्तते इति पूर्वार्धेन उक्तः। ततोपि तमपि अतिशेते, तमपि कृतघ्नमपि अतिशेते। कः? तमपि क्रियमाणघ्नः। कृतघ्नः इति कः? यः उपकारं प्राप्य तदनन्तरम् उपकारिणे द्रुह्यति, सः कृतघ्नः। उपकारसमाप्त्यनन्तरं
यः उपकार्ये क्रियमाणे एव उपकारम् अनुभवन् एव उपकारिणे द्रुह्यति सः क्रियमाणघ्नः। सः कृतघ्नादपि दुष्कृततरः दुष्कृतितरः ततोपि दुष्कृतितरः भवति करिष्यमाणघ्नः। अयं मम उपकारं करिष्यति इति जानन्नपि उपकरिष्यमाणाय पुरुषाय यः द्रुह्यति सः करिष्यमाणघ्नः इति कृतघ्नानामेव तिस्रः कोट्यः प्रदर्शितः आचार्यैः। अस्य कृतघ्नताख्यस्य दोषस्य एव प्रतिकोटिभूतः गुणः कृतज्ञत्वाख्यः गुणः। अयं गुणः मनुष्येषु भवेदेव। अयं गुणः भवति चेत् मनुष्यस्य वस्तुतः सर्वविध उत्कर्षः भवति, मनुष्यम् उत्कर्षयति अयं गुणः। अस्तु, भगवती अस्य गुणस्य प्रसङ्गः वर्तते वा? यतः भगवान् कस्यचिदपि उपकारं नापेक्षते। किञ्च अन्यत् कोऽपि जगति तादृशः पुरुषो नास्ति, तादृशः जीवः नास्ति यः भगवन्तम् उपकर्तुं प्रभवेत्। अतः जीवेषु भगवन्तं प्रति उपकर्तृत्व दौर्लभ्यात् भगवती जीवैः क्रियमाणस्य उपकारस्य असम्भवात् भगवता कमुद्दिश्य कृतज्ञतारूपः गुणः धर्तव्यः प्रकाशयितव्यश्च इति आकांक्षा आशंका सर्वेषाम् अस्माकं सम्भवति। यतः सः आत्मा रामः नित्यतृप्तः अवाप्तसमस्तकामः सत्यसङ्कल्पः सत्यकामः, तस्य किन्नाम दुर्लभं भगवतः। तं कश्चित् उपकुर्यात् इति सर्वथा इदं व्याहतं वचः। अतः उपकारिणम् उद्दिश्य अयं गुणः भवति कृतज्ञताख्यः। भगवान् कथं कृतज्ञतां धारयति? अतः भगवती कृतज्ञताख्यः गुणः न सम्भवति। कुतः? उपकारिणः असम्भवात्। भगवन्तं प्रति उपकारी एव कश्चित् न सम्भवति। भगवान् उपकार्यः कथमपि न भवति इति कृत्वा एव भगवती कृतज्ञताख्यः गुणः न सम्भवति इति अस्माभिः युक्त्या ज्ञातुं शक्यते। परन्तु इमां युक्तिं निरस्यति भगवत् वचनजातं भगवद् व्यवहारजालं च। भगवतः वचनं वर्तते गीतासु, चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन, आर्तः जिज्ञासुः अर्थार्थी ज्ञानी च भरतर्षभ इति प्रसिद्धः श्लोकः भगवता गीतः। भक्तानां वर्गचतुष्टयं प्रतिपादितम्। आर्तः दुःखी, संसारभोगकामः आर्तः, संसारदुःखं संसारे इष्टं प्राप्तुमिच्छन् भगवन्तं भजते सः आर्तः। संसारदुःखं निवृत्तिकामः सः आर्तः। अर्थार्थी, अर्थान् अपेक्षते। ऐहिकामुष्मिकम् अर्थजातं यः अपेक्षते सः अर्थार्थी भक्तः। आर्तः अर्थात् जिज्ञासुः, आत्मस्वरूपावाप्तिकामः यः आत्मदर्शनम् इच्छति सः जिज्ञासुः। ज्ञानी, ज्ञानी नाम तत्त्वहित पुरुषार्थ याथात्म्य ज्ञानवान्, यः तत्त्वं सम्यक् जानाति, उपाय तत्त्वावाप्त्युपायः कः इति सम्यक् जानाति, परमपुरुषार्थः कः इति यः सम्यक् जानाति सः ज्ञानी। ज्ञानी भक्तः यः सर्वमपि वासुदेवमयमेव इति यः जानाति, वासुदेवः सर्वम् इति यः जानाति सः ज्ञानी भक्तः इति भगवता भक्तेषु चतुर्विधेषु अयं विभागः प्रदर्शितः। अत्र येषु चतुर्विधेषु भक्तेषु तेषां ज्ञानी नित्ययुक्तः इति ज्ञानिनः प्रशंसा कृता। तदनन्तरं भगवता किमुच्यते? उदाराः सर्व एवैते इति उच्यते। ज्ञानीत्वात्मैवमेव तमिति उच्यते।
सर्वे एव एते चतुर्विधाः भक्ताः उदाराः। उदारशब्दस्य कः अर्थः? तत्र श्रीरामानुजाचार्यैः उदारशब्दस्य अर्थः कृतः वदान्यः इति। वदान्यः नाम यः दानी, यः दाता वर्तते सः वदान्यः उच्यते। याचकं प्रति वद, अन्यत् वद, अन्यत् वद, अन्यमर्थं वद, किमिच्छसि तद्वद इति यः वद अन्यत् वद अन्यत् वद अन्यत् इति मुहुः याचकान् उद्दिश्य कथयति, याचनाय प्रेरयति याचकान्, सः वदान्यः इति उच्यते। एते सर्वेपि चत्वारः भक्ताः वदान्याः दानिनः इति भगवान् घोषयति गीतायां। परन्तु वस्तुतः वस्तुगतिः का? सर्वेपि चत्वारः अपि भक्ताः भगवत्समक्षं याचकाः। भगवान् एव तेषां योगक्षेम निर्वाहकः वर्तते, दाता भगवान् एव वर्तते। परन्तु भगवान् अत्र अर्जुनम् उपदिशति एते चत्वारः भक्ताः उदाराः दातारः। किं प्रददति एते इति अस्माकं संशयः स्यात्। तत्र भाष्यकारैः उदाराः इत्यस्य वदान्याः इत्यर्थः कृतः। तत्र तात्पर्यचन्द्रिकायां भाष्यटीकायां वेदान्तदेशिकाचार्यैः उक्तं सकलफलप्रदत्वलक्षणं परमौदार्यमेव हि मम सर्वस्वं। भगवान् आत्मीयेषु गुणेषु सर्वस्वभूतं गुणं कं गुणं मन्यते? सर्वफलप्रदत्वरूपं, सर्वमपि फलम् अहमेव ददामि, सर्वफलप्रदत्वं मयि वर्तते इति भगवान् तद् आत्मनि विद्यमानं दातृत्वम् आत्मनः सर्वस्वं मनुते। तच्च सर्वफलप्रदत्वं प्रतिग्रहीतृसापेक्षं। यदि प्रतिग्रहीता नास्ति चेत् भगवती फलप्रदत्वं न सिद्ध्येत्। अतः भक्तः आगत्य यः कश्चिदपि भवतु, आर्तो वा भवतु, अर्थार्थी वा भवतु, जिज्ञासुर्वा भवतु, कञ्चिदपि अर्थं भगवन्तं याचते चेत् भगवती तादृश तत्फलप्रदत्वरूपः गुणः सिद्ध्यति इति मत्वा भगवान् मयि सर्वफलप्रदत्वरूपगुणसाधकाः, अतः इमे भक्ताः उदाराः, मम गुणपूर्तिदायिनः इमे भक्ताः इति भगवद्वचनात् विज्ञायते इति भाष्यटीकाभ्याम् अयमर्थः ज्ञायते। अनेन सर्वेणापि इदानीं प्रकरणेन कमर्थं प्रतिपादयितुम् इच्छामि अहं, भगवान् भक्तान् उपकारिणः मन्यते। यतः भक्ताः एव भगवती सर्वफलप्रदत्वरूपं गुणं स्थिरीकुर्वन्ति, साधयन्ति इत्यतः भक्ताः एव भगवता वदान्यत्वेन, उदारत्वेन, उपकारित्वेन भक्ताः उपश्लोक्यन्ते। इदानीम् उपकर्तारः भगवन्तं प्रति उपकर्तारः भगवद्दृष्ट्या भक्ताः। तादृशम् उपकारं भगवान् आत्मनः अनुमनुते। अतः उपकार्यः भगवान् जातः, उपकारिणः भक्ताः जाताः। तेषां विषये भगवान् कार्तज्ञं बिभर्ति इति इदानीं वक्तव्यं। श्रीरामचन्द्रे तादृशं कार्तज्ञं कुत्र कुत्र अभिव्यक्तम्, अनन्तरं कृतज्ञताविष्काररूपेण भगवता किं कृतम् इत्यपि अस्माभिः रामायणानुसारं द्रष्टव्यम्। तो इममेव श्लोकं भगवतः उदाराः सर्व एवैते ज्ञानित्वात्मैवमेव तम् इति भगवता यत् गीतम्, इदमेव भगवद्वचनम् आलम्ब्य श्रीमद्भागवते सूतेन शौनकमहर्षीन् प्रति उक्तम्, अकामः सर्वकामो वा मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् इति। अतः कश्चित् कामरहितः कामनारहितो वा भवतु, सर्वमपि कामयतां, मोक्षं वा कामयतां, सः तीव्रेण भक्तियोगेन परमं पुरुषं यजेत। सः कः? उदारधीः, उदारबुद्धिः। कः अर्थः? वदान्यबुद्धिः, भगवद्दृष्ट्या। यतः सः भगवन्तं भजते, अतः सः उदारधीः।
इति अर्थः। अस्तु, इदानीं भगवतः वदान्यतं श्रीरामभद्रस्य कृतज्ञताख्यं गुणम् अनुभवामः। अस्य गुणस्य अनुभवाय अस्माभिः इदं ज्ञातव्यं, कश्चित् उपकारी वर्तते, भगवान् च उपकृतः वर्तते इति। किञ्च अयं विषयः श्रीरामायणे अपि प्रतिपादितः। अयोध्याकाण्डे प्रारम्भे एव यदा साकेतनिवासिनः महाराजं दशरथं प्रति भगवतः गुणान् गणयामासुः, तादृशगुणवर्णनप्रसङ्गे कश्चित् एकः गुणः तैः उक्तः। कथञ्चित् उपकारेण कृतेनैकेन तुष्यति न स्मरत्यपकाराणां शतमप्यात्मवत्तया इति। कथञ्चिदपि, यद्यपि रामचन्द्रस्य उपकारः करणीयः, तस्य सेवा करणीया इति भावना नास्ति। अस्माकं गृहे बहु जलबाहुल्यं वर्तते, अतः जलं बहिः एव क्षेपणीयः, अथवा धूलीनाम् उत्पतनं भवति, अतः गृहद्वारि जलसेचनं करणीयम् इति बुद्ध्या वा कश्चित् पूर्णघटम् आदाय बहिः गृहान् निस्तरति। तस्मिन् क्षणे श्रीरामचन्द्रः आगच्छति चेत् मार्गे रामचन्द्रः किं चिन्तयति? यद्यपि सः उपकारं न कृतवान्, स्वस्य गृहस्य सेचनार्थं निर्णेचनार्थमेव जलम् आनीतवान्, भगवान् चिन्तयति मम शुभशकुनप्रदर्शनाय पूर्णघटम् आदाय अयं गृहात् बहिः निस्सरति, अहो अनेन अहम् उपकृतः इति भगवान् चिन्तयति इति तेषां साकेतवासिनाम् आशयः। कथञ्चित् उपकारेण कृतेन एकेन तुष्यति। एक एव तादृशः कथञ्चित् उपकारः क्रियते चेदपि सः तुष्यति। कदा पर्यन्तं जन्मजन्मान्तरं यावत् तुष्यति। तमेव उपकारं मनसि कृत्य कदाचित् सन्दर्भम् अन्विष्य तम् अनुगृह्णाति। अपकाराः क्रियन्ते चेत् न स्मरति अपकाराणां शतमपि आत्मवत्तया अयं मदीयो जनः इति मत्वा बहून् अपि अपराधान् सः न स्मरति इति भगवतः गुणः अत्र साकेतवासिभिः उक्तः। अत्रैव कथञ्चित् उपकारेण कृतेनैकेन तुष्यति इत्यत्रैव भगवतः कृतज्ञता इति गुणः आविष्कृतः। अयं कथञ्चित् कृतेनापि उपकारेण कार्तज्ञं बिभर्ति इति प्रतिपादितम्। इत्थं च कार्तज्ञं कुत्र कुत्र भगवता भृतं धारितम् इति इदानीं वयं पश्यामः। प्रारम्भे एव श्रीविश्वामित्रप्रसङ्गे भगवान् विश्वामित्रः समागतः, अयोध्यां प्राप्य महाराजं दशरथं सर्वमपि असुरवृत्तान्तं श्रावयति। राक्षसैः क्रियमाणम् उपद्रवं श्रावयति। अनन्तरं किं याचते? तत्र दशरथस्य काचित् जिज्ञासा समुदिता स्यात्। अतः स्वयं विश्वामित्रः किं कथयति? अहं यद्यपि अहं पूर्वं राजा आसम्, अतः राज्ञाम् उपयुक्तानि यानि अस्त्राणि, याश्च अस्त्रविद्याः, ताः अस्त्रविद्याः तानि च अस्त्राणि सम्यग् अहं जानामि। किञ्च इदानीं ब्रह्मर्षिः, अतः स्वकीयवचनबलेनैव सर्वानपि तान् असुरान् अहं परासितुं प्रभवामि। तथापि तथाविधा हि साचर्या न शापस्तत्र युज्यते। मया तथाविधा व्रतं गृहीतं, तथाविधा चर्या, तथाविधम् अनुष्ठानं स्वीकृतं, यत्र शापदानं न युज्यते, मया क्रोधः कर्तुं न शक्यते। अतः तस्य अनुष्ठानस्य यज्ञस्य रक्षणाय अहम् अत्र आगतः। अतः रक्षणार्थं मह्यं तव पुत्रं देहि इति रामभद्रं दशरथं याचते। एवं श्रवणमात्रेणैव भगवान्
सागरनिमग्नस्वान्तः अस्य विश्वामित्रस्य अहं कथम् उपकुर्याम् इति चिन्तयति। अस्य महर्षेः कथमुपकरोमि अहम् इति भगवतः चिन्ता जायते। कुतः किं कृतम् अनेन महर्षिणा? सः महाराजं दशरथं न सहायं वाञ्छति। सः महर्षिः इतरानपि नृपान् न सहायान् वाञ्छति। सः महर्षिः अनेकाः देवताः यज्ञैः तपोभिः स्वयं प्रीणिताः, ताः अपि देवताः सहायत्वेन न अपेक्षते अयं महर्षिः। अयं महर्षिः स्वयं सामर्थ्यशाली अपि, स्वकीये बले अपि स्वरक्षायां तस्य नैर्भर्यं नास्ति, किन्तु स्वरक्षापेक्षां प्रकटयति रामभद्रात्। रामभद्रादेव मम रक्षणं भवतु इति सः महर्षिः अपेक्षते। इमामेव रक्षापेक्षां वीक्ष्य भगवान् अस्मिन् महर्षौ वदान्यत्वं चिन्तयित्वा कार्तज्ञं बिभर्ति। यः भक्तः आर्तः अर्थार्थी वा, सर्वत्रापि वदान्यत्वं वर्तते। पूर्वम् उक्तमेव, इदानीमेव उक्तम्। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भर्तृषभः उदाराः सर्व एवैते इति भगवद्गीता प्रमाणबलात् भगवन्तं कश्चित् अपेक्षते चेत् सः भगवद्दृष्ट्या वदान्यः उदारः। इदानीं स्वरक्षापेक्षां, यज्ञरक्षापेक्षां रामभद्रात् रक्षा अपेक्षिता श्रीविश्वामित्रेण। अतः विश्वामित्रे भगवतः अपारा कृतज्ञता समजनी। किञ्च कृतज्ञताः आविष्करणं कथं करोति भगवान्? स्वयम् अतिप्रसन्नः सन् महर्षेः अनुसरणं करोति। किं कुर्याम् अस्य महर्षेः अहं किं कुर्याम् इति चिन्तयन् तस्मै महर्षये स्व आचार्यपदवीं प्रददाति भगवान्। यतः भगवता कापि विद्या महर्षेः विश्वामित्रस्य सकाशात् अधिगन्तव्या इति नास्ति। सर्वज्ञात् वसिष्ठात् सर्वाः अपि विद्याः भगवान् जग्राह। धनुर्विद्यायां लोके अद्वितीयात् महाराजात् दशरथादेव धनुर्विद्यामपि भगवान् जग्राह। याः अवशिष्टाः विद्याः सर्वाः अपि विद्याः वसिष्ठादेव महर्षेः ज्ञातुं शक्यन्ते, तथापि भगवान् स्वकीयकार्तज्ञ आविष्करणाय स्व आचार्य पदे महर्षिं विश्वामित्रं प्रतिष्ठापयति। तस्मादपि महर्षेः अनेकाः विद्याः भगवान् सङ्गृह्णाति। किञ्च देव्याः प्रापकत्वेन महर्षिं विश्वामित्रमेव निमित्तीकरोति। अत्र विश्वामित्रः एव योजकः भवति भगवत्याः जानक्याः भगवतो रामभद्रस्य च मेलने। अतः अयं कृतज्ञतायाः आविष्कारः भगवता विश्वामित्रमहर्षिविषये एवं कृतः इति वर्णितं वर्तते। अतः विश्वामित्रस्य महर्षेः यः धर्माख्यः पुरुषार्थः, धर्मरक्षणाय यज्ञाख्यः यः परमो धर्मः, तस्य धर्मस्य रक्षणाय अपेक्षितः रामभद्रः महर्षिणा भगवांश्च तादृशं तस्य धर्मं शतगुणं कुर्वन् तं यज्ञं ररक्ष। अतः धर्माख्यः पुरुषार्थः प्रदत्तः भगवता महर्षये विश्वामित्राय। अत्र एतादृशः कृतज्ञताविष्कारः कृतः। कृतज्ञताविष्काराय निमित्तभूतः उपकारः कः? रक्षापेक्षा। महर्षिणा रामभद्रः एव यज्ञं रक्षतु इति अपेक्षा कृता।
इमाम् अपेक्षामेव उपकारत्वेन मत्वा भगवता कृतज्ञता विष्कृता इति वर्णितम्। इतः परं वनगमनसमये भगवान् कैकेय्याः राज्ञ्याः वचनम् अङ्गीकृत्य स्ववेश्मा आगच्छति। तत्र सीतालक्ष्मणाभ्यां बहुधा अनुनीतः तावपि अनुनेतुं सम्मन्यते। ततः परं स्वस्य यावत् धनमासीत् तावत् धनं सर्वमपि तेभ्यः भगवान् ददाति, धनदानं करोति, किञ्चिदपि अवशिष्टं न स्थापयति न वा नयति। सर्वेभ्यः भगवता धनदानं कृतं, सर्वस्वदानं कृतं वनगमनात् पूर्वं। तस्मिन्नेव समये एतद् वृत्तान्तं विज्ञाय त्रिजटः नाम कश्चित् ब्राह्मणः परमदरिद्रः वने वसति। अयोध्यायां नगरे तस्य गृहं नास्ति, दूरे वने तस्य गृहं वर्तते। वने तं त्रिजटं नाम स्वकीयं पतिं क्षेत्रे लाङ्गुलकुद्दालाभ्यां कार्यं कुर्वन्तं वीक्ष्य तस्य पत्नी तं प्रेरयति, रामभद्रं किञ्चित् शरणं गच्छतु इति। सः आगत्य भगवन्तं रामभद्रं शरणं गत्वा भगवतः सकाशे भगवन्तं याचते। सः निर्धनः बहुपुत्रोऽस्मि, राजपुत्रमहाबल, क्षतवृत्तिः वने नित्यं प्रत्यवेक्षस्व मामिति। अहं निर्धनः अस्मि, अहं बहुपुत्रः अस्मि, हे राजपुत्र, हे महाबल, मम वृत्तिरपि नास्ति, मां प्रत्यवेक्षस्व, मामपि त्वम् ईक्षस्व इति सः प्रार्थयते। सः भगवन्तम् उक्तवान्, मां प्रत्यवेक्षस्व इति उक्तवान्। इमाम् एव कटाक्षण अपेक्षां निमित्तीकृत्य भगवान् तद्विषये महत् अनितरसाधारणं कार्तज्ञम् आविश्चकार। तत्रैव विज्ञायते कथं भगवता किं कृतं। तं परिष्वज्य धर्मात्मा भगवान् रामचन्द्रः तं परिष्वज्य इति। भगवतः आलिङ्गनं बहु दुर्लभं रामभद्रस्य। भगवतः कृष्णस्य आलिङ्गनं सुलभं, सर्वैः प्राप्यते, परन्तु रामभद्रस्य आलिङ्गनं बहु दुर्लभं। श्रीमता हनुमता प्राप्तं, श्रीलक्ष्मणेन प्राप्तं, अनेन त्रिजटेन प्राप्तं। तं परिष्वज्य धर्मात्मा आतस्मात् सरयूतटात् आनयामास तागावः त्रिजटस्य आश्रमं प्रति इति। बह्वीः गाः सः विश्राणनीचकार इति वर्णनं, सः दापयामास इति वर्णितं। तत्र बहुभ्यः अर्हेभ्यः भगवता दानं दत्तं, परन्तु दानसमये आलिङ्गनं कृतं कस्यचित् इति कुत्रापि न वर्णितं। परन्तु अस्मै त्रिजटाय भगवता ईदृशं दानं दत्तं परिष्वङ्गेन सह। को हेतुः? भगवता कृतज्ञताविष्कारः कृतः। ओहो, अहं कृतज्ञो जातः, त्वया मम उपकारः कृतः। न कीदृशः उपकारः? सः भगवन्तं याचते। यः भगवत्सम्मुखम् आगत्य याचते, भगवान् याचनामेव उपकारं मनुते इति इदानीम् उक्तमेव। सर्वत्रापि कृतज्ञतायाः हेतुः भगवत्साम्मुख्यमेव। कश्चित् भगवतः साम्मुख्यं करोति चेदेव तावतैव भगवान् तस्य उपकारं मनुते। इदानीं त्रिजटाख्याय विप्राय कृतज्ञताविष्काररूपेण भगवता अर्थरूपः पुरुषार्थः प्रदत्तः, धर्मः अर्थः उक्तः। इतः परं सुग्रीवप्रकरणं पश्यामः। सुग्रीवविषये भगवता प्रदर्शितं कार्तज्ञं तदपि अन्यादृशमेव। सुग्रीवेण किं कृतं? सुग्रीवस्तु आर्तः सन् भगवद्भक्तिं न चकार, जिज्ञासुः अपि न, अर्थार्थी तु आसीत्, परन्तु अर्थार्थी सन् भगवद्भजनं कृतवान् इति नास्ति, ज्ञानी अपि न। तस्ति आर्तो जिज्ञासुरर्थार्थी ज्ञानी इति भगवता
उपदिष्टेषु चतुर्विधेष्वपि भक्तेषु सुग्रीवस्य गणना न सम्भवति। अनेके हेतवः प्रदर्शयितुं शक्यन्ते, तदिदानीं मास्तु। सुग्रीवे चतुर्विधेषु भक्तेषु सुग्रीवस्य समावेशः न सम्भवति इति तस्य उदारत्वं कथम्? उदाराः सर्व एव इति भक्तविषये भगवता उक्तं। सुग्रीवे उदारत्वं नास्ति। उदारत्वं नास्ति चेत् उपकारित्वं नास्ति। उपकारित्वं नास्ति चेत् सुग्रीवे भगवता कृतज्ञता कथं धारयितुं शक्यते सुग्रीवविषये? यतः कृतज्ञतागुणः उपकृतेन उपकारिणं प्रति धर्तव्यः गुणः। सुग्रीवे उपकारिता नास्ति इति अस्माभिः वक्तुं शक्यते, परन्तु भगवतः दृष्टिः अन्यादृशी। सुग्रीवेण किं कृतं? यदा रामलक्ष्मणौ श्रीशबर्याः उपदेशानुसारेण मतङ्गवनप्रान्तेषु विहरतः तौ विलक्षणरूपसम्पन्नौ युवानौ दृष्ट्वा भीतः सुग्रीवः श्री हनुमन्तं प्रेषयति तयोः वृत्तान्तज्ञानाय। हनुमांश्च आगत्य भगवन्तं सलक्ष्मणं सर्ववेद समानैः वचनैः भाषते। वेदतुल्यत्वं कुत्रापि नास्ति, परन्तु हनुमद्वचनेषु सर्ववेदसुगन्धः सर्ववेदपरिमलः अनुभूयते भगवता। हनुमतः या प्राप्तिः रामायणमहामाला रत्नभूतः यः हनुमान्, तेन सह भगवतः यः सङ्गमः सञ्जातः, भक्तरत्नभूतं हनुमन्तं स्वसकाशे प्रेषितवान् अयं सुग्रीवः इति मत्वा सुग्रीवस्य उपकारितां भगवान् अनुसन्धत्ते। हनुमत्सदृशं सचिवं मन्निकटे प्रेषितवान् अयं, हनुमत्सदृशं भक्तं मन्निकटे प्रेषितवान् इति भगवता भगवतः उपकारानुसन्धानशैलीयम्। अतः सुग्रीवं प्रत्यपि भगवतः कृतज्ञताबुद्धिः वर्तते। भगवता कृतज्ञताविष्कारः कथं कृतः? भगवता वालिवधः कृतः सुग्रीवस्य कृते। अनन्तरम् उभयोः मध्ये पणः कीदृशः आसीत्? वालिवधानन्तरं सुग्रीवः यदा राज्यं प्राप्स्यति तदनन्तरं सीतान्वेषणाय सः प्रयतिष्यते इति पणः आसीत्। परन्तु स्वयं भगवान् किं कथयति? इदानीं अन्वेषणं मास्तु, चातुर्मास्यं वर्षा ऋतुः आगच्छति, अतः भवान् सुग्रीवः इदानीम् अभिषिञ्चस्व राज्ये च सुहृदः सम्प्रहर्षय। त्वमिदानीं राज्याभिषेकं समनुभूय स्वकीयान् सुहृदः पूर्वं सम्प्रहर्षय, मम प्रहर्षणम् अनन्तरं भवतु, त्वं कामान् अनुभव इति भगवान् सुग्रीवं विसृजति। अतः सुग्रीवस्य कृते कटाक्षेणैव सर्वकामसमृद्धां किष्किन्धां कलयित्वा तान् कामान् अनुभवितुं सुग्रीवं भगवान् अनुमनुते। इत्थं स्वकीयस्य स्वार्थस्य सिद्ध्यै हनुमन्तं प्रेषितवान् सुग्रीवः, परन्तु भगवान् हनुमत्सदृशं भक्तं मन्निकटे प्रेषितवान् अयं सुग्रीवः इति मत्वा सुग्रीवे कृतज्ञतां धारयित्वा कृतज्ञताविष्काररूपेण सुग्रीवाय कामरूपः पुरुषार्थः भगवता प्रदत्तः। इत्थं धर्माख्यः पुरुषार्थः भगवता विश्वामित्राय महर्षये प्रदत्तः। अर्थरूपः पुरुषार्थः भगवता त्रिजटाय विप्राय प्रदत्तः। कामरूपः पुरुषार्थः भगवता सुग्रीवाय प्रदत्तः। किञ्च अर्थरूपः पुरुषार्थः भगवता विभीषणाय अपि दत्तः। विभीषणेनापि किं कृतं भगवतः उपकारः कः कृतः? सर्वमपि त्यक्त्वा विभीषणः आगतः। भगवते कश्चित् उपकारः विभीषणेन कृतः
इति नास्ति। यतः भगवान् स्वयमेव कथयति अङ्गुल्यग्रेण तान् हन्याम् इच्छन् हरिगणेश्वर इति। मम केनापि उपकारः कर्तव्यः इति नास्ति, मम केनापि अपकारः कर्तुं न शक्यते इति साक्षात् भगवद्वचनं युद्धकाण्डे सुग्रीवं प्रति। अतः सर्वानपि राक्षसान् यक्षान् किन्नरान् पिशाचान् अहम् अङ्गुल्यग्रेण हन्याम् इति भगवद्वचनं। विभीषणेन किं कृतं? विभीषणः भगवतः चरणयोः निपत्य परित्यक्ता मया लङ्का मित्राणि च धनानि च भवद्गतं च मे राज्यं जीवितं च सुखानि च इति भगवत्समक्षं रोदिति। मया लङ्का परित्यक्ता, मया मित्राणि अपि परित्यक्तानि, धनानि अपि परित्यक्तानि, इदानीं भवानेव मम सर्वस्वं, मम जीवितं भवद्गतं, मम सुखं भवद्गतम् इति सः कथयति। एतावत् कथनमेव भगवतः कृते पर्याप्तम् इदानीम्। ओहोहो, अनेन महान् उपकारः कृतः, मद्गतं स्वकीयं जीवितम् इति कथयति अयं विभीषणः। अस्य विभीषणस्य कृते भगवता प्रदर्शितः कार्तज्ञाविष्कारः अन्यादृशः अनितरसाधारणः कुत्रापि एवं न दृश्यते। किं कृतं भगवता विभीषणाय? तदानीमेव भगवता विभीषणस्य लङ्कायाम् अभिषेकः कृतः। कदा? समुद्रतरणात् पूर्वमेव अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामः। इदानीं सेतुबन्धनं न जातं, समुद्रतरणं न जातं, युद्धं न जातम्, अत्रैव धनुष्कोट्यामेव विभीषणम् अभिषिच्य रामः कृतकृत्यस्सञ्जातः इति वर्णितम्। अत्र श्लोकस्य व्याख्या वर्तते। कृतकृत्यः भगवतः कृतकृत्यता कीदृशी इति, परन्तु भगवतः कार्तज्ञाविष्कारार्थं किं किं कृतम् इति इदानीं वक्तव्यं, तद्वदामि। भगवान् तदानीं विभीषणनिकटे पृच्छति, विभीषण आख्याहि मम तत्त्वेन राक्षसानां बलाबलम् इति। अस्मिन्नेव पद्ये भगवतः हृदयहार्दं सर्वस्वं भगवता प्रकटीकृतं। किं वर्तते तथा अस्मिन् पद्ये? भगवता किमुक्तम्? आख्याहि मम तत्त्वेन, भगवतः विभीषणं प्रति इदं वचनम्, आख्याहि मम तत्त्वेन राक्षसानां बलाबलम् इति। अस्य श्लोकस्य यः सामान्यः अर्थः स तु सर्वैरपि ज्ञायते एव, सर्वैरपि संस्कृतज्ञातृभिः। अस्य श्लोकस्य हार्दार्थः कः इति विज्ञातुं ततः पूर्वं कञ्चित् उदन्तं श्रावयामि। राज्याभिषेक अनन्तरं यदा सर्वेपि राक्षसाः, वानराः, वृक्षाः प्रतिनिवर्तन्ते, तस्मिन् काले विभीषणः भगवन्तं याचते, अहं भगवद्वियोगं न सहे, अहं भगवन्तं विहाय कुत्रापि गन्तुं नेच्छामि इति विभीषणः भगवन्तं वदति। तस्मिन् अवसरे भगवान् विभीषणमाह, हे विभीषण, त्वं गच्छ, त्वं मम सर्वस्वं वर्तते, त्वम् इदं नय इति स्वकीयं कुलदैवं ददाति श्रीरङ्गनाथम्। इक्ष्वाकुकुलधनभूतं, इक्ष्वाकुकुलदैवतं विभीषणाय भगवान् ददाति। एवं दातुं शक्यते वा? एवं दातुं शक्यते वा? भगवता अर्जितं वा, रामभद्रेण अर्जितं वा? इदं न महाराजेन इक्ष्वाकुणा प्राप्तं तत्। सः श्रीविग्रहः रङ्गनाथस्य, रङ्गनाथमन्दिरम् इक्ष्वाकुमहाराजेन प्राप्तं, वंशपार्यं पारम्पर्यक्रमेण भगवता प्राप्तं, रामभद्रेण प्राप्तं। ततः परं भगवद्वंशीयाः ये भवन्ति राजानः, तेषां खलु अधिकारः, इक्ष्वाकुवंशीयाः ये राजानः तेषाम् अधिकारः भगवत्सेवायां राक्षसाय कथं भगवता दातुं शक्यते इति सर्वैरपि कैश्चित् प्रश्नः क्रियते। परन्तु भगवतः हृदयम् अजानद्भिरेव अयं प्रश्नः क्रियते। भगवतः हृदयं किमुक्तं तेन विभीषणेन शरणागतिकाले? मया सर्वं त्यक्तं, मया लङ्का त्यक्ता, मया मित्राणि त्यक्तानि, मया बन्धवस्त्यक्ताः, मया कुलं त्यक्तं, मया दाराः त्यक्ताः, मया सुखं त्यक्तं, सर्वं त्यक्त्वा भवन्निकटम् अहम् आगतम् इति वदति। तर्हि भगवान्
मम कुलमेव तव कुलं भवानपि इदानीम् इक्ष्वाकुवंश्यः इति भगवतः बुद्धिः वर्तते। इदानीं विभीषणाय श्रीरङ्गनाथदानावसरे भगवतः बुद्धिः अहम् ऐक्ष्वाकः ऐक्ष्वाकाय एव अहं राघवः राघवाय एव विभीषणाय रघुकुलधनभूतम् इक्ष्वाकुकुलधनभूतं श्रीरङ्गदैवतं ददामि इति भगवतः अभिसन्धिः। अतः भगवान् अराघवाय ऐक्ष्वाकवाय नागच्छति अस्तु भगवान् अराघवाय न ददाति अराघवाय विभीषणाय न ददाति किन्तु राघवाय एव विभीषणाय ददाति। भगवान् विभीषणं राघवमेव मनुते इति भगवता तादृशः मम कृते सर्वं त्यक्त्वा आगतः अयम् इमम् अहं स्वकुलीनं यदि अहं न मन्ये चेत् तर्हि मया कृतघ्नता आचरिता स्यात् इति भगवतः बुद्धिः। अत एव भगवान् आख्याहि मम तत्त्वेन राक्षसानां बलाबलम् इति पूर्वं पृष्टवान्। युद्धकाण्डात् युद्धात् पूर्वं कः अर्थः? विभीषणस्य निकटे प्रश्नकरणसमये लङ्काराज्यस्य बलं किं दौर्बल्यं किम् इति प्रष्टव्यम् अथवा रावणस्य बलं किं दौर्बल्यं किम् इति प्रष्टव्यं। तत्र ये तावत् सेनानिनः सन्ति महारथाः अतिरथाः सन्ति तेषां बलं किं दौर्बल्यं किम् इति प्रष्टव्यं। परन्तु भगवता किं पृच्छ्यते? राक्षसानां बलं किं दौर्बल्यं किम् इति पृच्छ्यते। कः अर्थः? इदानीं विभीषणः राक्षसः नास्ति इति भगवतः अभिप्रायः। इदानीं विभीषणः राक्षसः नास्ति, तेन त्यक्तं कुलं, सः इदानीं मत्कुलीनः सञ्जातः। मम यः वंशः स एव तस्यापि वंशः। यः अहं राघवः तथैव अयं विभीषणमपि राघवः, अयमपि काकुत्स्थः, अयमपि ऐक्ष्वाकः। अतः अयं राक्षसः नास्ति। अतः एतत् निकटे राक्षसानां बलाबलं किम् इति प्रष्टुं शक्यते इति मत्वा भगवता आख्याहि मम तत्त्वेन राक्षसानां बलाबलम् इति पृष्टम्। अत्रैव भगवतः कार्तज्ञाविष्कारः तत्रैव द्योतितः। परन्तु यदा भगवता रङ्गनाथश्रीविग्रहः प्रदत्तः तत् कथयित्वा इदमुच्यते चेत् भगवता वस्तुतः विभीषणः सकुलीनत्वेन मतः इति अस्माभिः ज्ञातुं शक्यते। विभीषणायापि भगवता अर्थाख्यः परमपुरुषार्थः प्रदत्तः। इतः परं भगवत्याः देव्याः जानक्याः रक्षणाय स्वकीयान् प्राणान् एव भगवते अर्पितवते श्रीजटायुषे भगवता प्रकटितः कार्तज्ञ आविष्कारः सोऽपि विलक्षणः। भगवतः रामचन्द्रस्य गुणः सर्वोऽपि काष्ठां चुम्बति। कोऽपि गुणः न्यूनः, अस्मात् गुणात् अयं गुणः किञ्चित् न्यूनः इति वक्तुं न शक्यते। जटायुषे प्रदर्शितः कार्तज्ञः अपि अभूतपूर्वः। कथं? तत्र भगवता किं कृतं? सर्वमपि शास्त्रं कथयति ऋते ज्ञानान्न मुक्तिः नान्यः पन्था विद्यते अयनाय। अस्माकं प्रधानमन्त्री अपि वदति नान्यः पन्थाः विद्यते अयनाय इति। सर्वेषु शास्त्रेषु क्रन्दत्सु सत्सु ज्ञानहीनं योग्यताहीनं पक्षिषु चण्डालत्वेन कीर्तितं जटायुषं मोक्षपदवीं लम्भयति अयं भगवान्। या गतिः वीराणां, या च गतिः कर्तुप्रवरयाजिनां, या गतिः अग्निहोत्रिणां, या गतिः अपुनरावर्तिनां, तां गतिं त्वं गच्छ, मया त्वम् अभ्यनुज्ञातः गच्छ लोकान् अनुत्तमान् इति भगवान् जटायुषं मोक्षधाम प्रेषयति। अत्रैव भगवता स्वकीयम् ईश्वरत्वं प्रदर्शितं। रामभद्रेण कुत्रापि स्वकीयम् ईश्वरत्वं न प्रदर्शितं। सर्वत्र मानवमर्यादायां स्थित्वा एव सर्वाः अपि लीलाः भगवता कृताः। परन्तु जटायुषे कृतज्ञताविष्कारसमये भगवता स्वकीयम् ईश्वरत्वं बलात् प्रदर्शितमेव। यतः मोक्षप्रदत्वम् ईश्वरं विहाय मनुष्येषु न सम्भवति। मोक्षप्रदत्वं भगवतः एव असाधारणगुणः। जटायुषे भगवता किमुक्तं? मया त्वमभ्यनुज्ञातः अहमनुजाने त्वम् इष्टान् लोकान् गच्छ इति।
कथं मनुष्येण अनुज्ञातुं शक्यते। अतः श्रुतिमर्यादां समुल्लङ्घ्य इति रसेन उच्यते। वस्तुतः श्रुतिमर्यादोल्लङ्घनं नास्ति, सः अन्यः विषयः। कथं नास्ति इति सा चर्चा भिन्ना। परन्तु भगवतः गुणानुसन्धानवेलायां भगवतः गुणेन आत्मानं यदि वयं वेद्धुमिच्छामः तदानीम् एवमेव वक्तव्यं कि सर्वाः अपि मर्यादाः अतिविलङ्घ्य भगवान् जटायुषे मोक्षसाम्राज्यं प्रददौ इति। इत्थं पुनः एकवारं वदामि, कार्तज्ञाविष्कारस्वरूपतः एव भगवता विश्वामित्राय धर्माख्यं पुरुषार्थं, कार्तज्ञाविष्कारस्वरूपेण एव भगवता त्रिजटाय विभीषणाय च अर्थाख्यं पुरुषार्थं, कार्तव्यागि आविष्काररूपेणैव सुग्रीवाय भगवता कामाख्यं पुरुषार्थं, तथैव कार्तज्ञ आविष्करणार्थमेव भगवता जटायुषे मोक्षाख्यं पुरुषार्थं च दत्तम्। इत्थं भगवता स्वकीयस्य कार्तज्ञस्य आविष्कारः यः कृतः सः अनुपमः। इतः परं भगवता श्रीहनुमते कृतः यः कार्तज्ञ आविष्कारः वर्तते सः नितरां हृदयं द्रवयति। साक्षात् लक्ष्मीपतिः सर्वेश्वरः कर्तुम् अकर्तुम् अन्यथा कर्तुं शक्तः। अर्धाधिकमुहूर्तेन 14,000 रक्षसां भीमकर्मणां यः नाशितवान्, अर्धदिनेनैव लक्षसंख्याकं मूलबलं भस्मसात् कृतवान्, स्वकीयवचनबलेनैव पक्षिषु अधमं जटायुषं मोक्षसाम्राज्यं प्रापितवान्, स्वकीयपदरजो महिम्नैव भ्रष्टामप्यहल्यां पवित्रनामानं चकार। स एव भगवान् हनुमन्तं प्रति यदा कृतज्ञताविष्कारः करणीयः आसीत् तदानीं किं कथयति? मय्येव जीर्णतां यातु यत्त्वयोपकृतं हरे, नरः प्रत्युपकारार्थी विपत्तिम् अभिकाङ्क्षति। हे हनुमन्, त्वया यः जानक्याः वृत्तान्तः श्रावितः, तस्याः कुशलित्वं श्रावितं, तेन अहं पुनर्जीवितः। त्वया कृतस्य अस्य उपकारस्य कृते मया किमपि कर्तुं न शक्यते। मया अयोध्या दीयते चेदपि त्वया सीता मम प्राणाः, मम जीवितं त्वया प्रदत्तम्। अयोध्या दीयते चेदपि सीतायाः समक्षम् अयोध्या न किञ्चित्। मया वैकुण्ठसाम्राज्यं दीयते चेदपि महालक्ष्म्याः समक्षं तदपि न किञ्चित्। मया किं दातुं शक्यते? इदं लोकं वर्तते, परलोकः वर्तते, वैकुण्ठलोकः वर्तते, उभयलोकनायकः अहम्। यदि उभावपि लोकौ ददामि तदापि सीतायाः समक्षं नार्हतः षोडशीं कलाम्। उभौ लोकौ षोडशीमपि कलां सीतायाः नार्हतः। अतः मया किं दातुं शक्यते? यदि पुनः त्वं विवाहितः स्याः, तव पत्नी केनचित् राक्षसाधमेन अपहृता स्यात्, तस्याः कुशलवृत्तान्तम् अहं त्वत्समक्षं श्रावयेयं चेत् प्रत्युपकारः भवेत्। परन्तु अहं तत् कर्तुं नेच्छामि। नरः प्रत्युपकारार्थी विपत्तिम् अभिकाङ्क्षति। तदा मयापि तव विपत्तिः काङ्क्षणीया स्यात्, तवापि पत्नी अपहृता स्यात् इति मयापि चिन्तनीया भवेत्। अहं तत् चिन्तयितुं न शक्नोमि। अतः यत्त्वया उपकृतं मय्येव जीर्णतां यातु यत्त्वया उपकृतं। तव यः ममोपरि उपकारः वर्तते, अहं सर्वदा हनूमतः अधमर्णः अस्मि। तव आधमर्ण्यम् अहं सर्वदैव वक्ष्यामि इति भगवान् कथयति। इत्थं भगवता हनुमन्तं प्रति कृतः कृतज्ञताविष्कारः कीदृशः? स्वकीयं कर्तुम् अकर्तुम् अन्यथा कर्तुं सामर्थ्यरूपं गुणमपि भगवान् त्यक्तवान्। अहं प्रत्युपकार्थं कर्तुं न शक्नोमि इति भगवान् वदति। इत्थं भगवता श्रीरामायणे
कृतेषु कृतज्ञताविष्कारेषु प्रधानस्थलानि आदाय अस्माभिः भगवतः कृतज्ञत्वरूपः गुणः अनुभूतः। भगवतः इत्थं गुणानुभवे अस्माकम् अवकाशं प्रदत्तवद्भ्यः पवनव्यासमहोदयेभ्यः, घनश्याममहोदयेभ्यः, रघुवीरमहोदयेभ्यः, अन्ये च ये केचन सन्ति संस्कृतभारत्याः कार्यकर्तृभ्यः, ये कार्यकर्तारः, तेभ्यः सर्वेभ्यः पौनः पुन्येन धन्यवादान् समर्प्य विरमामि। नमोस्तु रामाय स लक्ष्मणाय।